श्रीकालभैरवाष्टक अंगसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्ष्यमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्ष्यमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अंगसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्ष्यमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं
नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमोकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवता विरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोलमानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमोकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवता विरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं
कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं
पालयन्तमात्मजातमादरात् पिता यथा श्रृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्ड मच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं श्रृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं श्रृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं श्रृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं श्रृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं श्रृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्ध्यशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं श्रृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं श्रृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा श्रृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्ड मच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं श्रृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं श्रृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं श्रृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं श्रृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं श्रृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्ध्यशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं श्रृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम्
अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवं मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवं नम्रकष्टनाशदक्ष्यमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवं काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवं सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवं कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्ष्यमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्ष्यपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवं पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवं मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवं नम्रकष्टनाशदक्ष्यमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवं काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवं सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवं कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्ष्यमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्ष्यपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवं पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम्
आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोलमानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्डमच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोलमानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं
भृङ्गसर्वगर्वहारि देहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवं पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवता विरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवं नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्ड मच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अङ्गसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारि देहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमूकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवता विरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्ड मच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम्
कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम् अंगसुन्दरत्वनिन्दिताङ्गजातवैभवं भृङ्गसर्वगर्वहारिदेहकान्तिशोभितं मङ्गलौघदानदक्षपादपद्मसंस्मृतिं शृङ्गशैलवासिनं नमामि कालभैरवम् पादनम्रमोकलोकवाक्प्रदानदीक्षितं वेदवेद्यमीशमोदवार्दिशुभ्रदीदितिम् आदरेण देवताभिरर्चिताङ्घ्रिपङ्कजं शृङ्गशैलवासिनं नमामि कालभैरवम् अम्बुजाक्षमिन्दुवक्त्रमिन्दिरेशनायकं कम्बुकण्ठमिष्टदान धूतकल्पपादपम् अम्बरादिभूतरूपमम्बरायिताम्बरं शृङ्गशैलवासिनं नमामि कालभैरवम् मन्दभाग्यमप्यरं सुरेन्द्रतुल्यवैभवं सुन्दरं च कामतोऽपि संविधाय सन्ततं पालयन्तमात्मजातमादरात् पिता यथा शृङ्गशैलवासिनं नमामि कालभैरवम् नम्रकष्टनाशदक्षमष्टसिद्धिदायकं कम्रहासशोभितुण्ड मच्छगण्डदर्पणं कुन्दपुष्पमानचोरदन्तकान्तिभासुरं शृङ्गशैलवासिनं नमामि कालभैरवम् काशिकादिदिव्यदेशवासलोल मानसं पाशिवायुकिन्नरेशमुख्यदिग्धवार्चितं नाशिताघवृन्दमङ्घ्रिनम्रलोकयोगदं शृङ्गशैलवासिनं नमामि कालभैरवम् सारमागमस्य तुङ्गसारमेयवाहनं दारितान्तरान्ध्यमाशु नैजमन्त्रजापिनां पूरिताखिलेष्टमष्टमूर्तिदेहसम्भवं शृङ्गशैलवासिनं नमामि कालभैरवम् कालभीतिवारणं कपालपाणिशोभितं खण्डितामरारिमिन्दुबालशोभिमस्तकं चण्डबुद्धिदानदक्षमक्ष्यतात्मशासनं शृङ्गशैलवासिनं नमामि कालभैरवम्।